पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। श्लोक नंबर 61। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वाशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु। धन्यवादः महोदय। महान् सन्तोषः। वयं 20तमे पाठे स्मः। अत्र लोट् कर्मणि लोट् भावे लोट् तस्मिन् विषये पाठः गतवर्गे अपि वयं पठितवन्तः। अस्मिन् वर्गे लोट् पूरयामः। कर्मणि लोट् भावे लोट् अद्य वयं पूरयामः। पुटसङ्ख्या 38 138 सर्वे स्वीकुर्वन्तु। यतोदाहरणं कर्मणि परिवर्तयत। अत्र कर्तरिवाक्यानि दत्तानि। वयं किं कुर्मः? कर्मणि मध्ये अथवा भावे मध्ये परिवर्तनं कुर्मः। उदाहरणं सेवकः भारं वहतु। सेवकेन भारः उह्यताम्। अत्र कः विषयः इत्युक्ते धातु स्वीकुर्मः। अनन्तरं तस्मात् परे यकारः योजयामः। अनन्तरं ते योजयामः। लट् मिलति। अत्र उह्यतां वह् धातु तस्य सम्प्रसारणं भवति। अतः उह् उह्यते। तद् उह्यते लट् लटि। तद् लोट् मध्ये उह्यतां वन्दते वन्दतां वन्दतां वन्देतां वन्दन्तां तादृशम् आत्मनेपदिरूपं भवति। अनन्तरम् अत्र कर्तृपदं तृतीयविभक्तिं स्वीकरोति। कर्मपदं प्रथमाविभक्तिं स्वीकरोति कर्मणि प्रयोगे। इदानीम् अत्र दत्तानि वाक्यानि कर्मणि प्रयोगे सन्ति। यदा भावे प्रयोगे वयं प्रविशामः
तस्मिन् विषये पश्यामः। सारथिः रथं स्थापयतु, कोऽपि वदति वा? सारथिना रथः स्थापयताम्। सारथिना रथः स्थापयताम्। अशुद्धम्। अन्य कोऽपि प्रयत्नं करोति वा? स्थाप्यताम्। पूर्णवाक्यम् आवश्यकम्। सारथिना रथः स्थाप्यताम्। अस्तु। योधाः शङ्खनादं शृण्वन्तु। योधैः शङ्खनादः श्रूयताम्। बहु उत्तमं। भवन्तः परमां गतिं प्रयान्तु। भवद्भिः परमा प्रयायताम्। परमा गतिं प्रयायताम्। अशुद्धं। भवान् वदतु जि। भवद्भिः परमागतिः प्राप्यताम्। अनन्तरं सः अश्वौ पश्यतु। तेन अश्वौ दृश्यताम्। पुनः तेन अश्वौ दृश्यताम्। अशुद्धमस्ति। अत्र इदानीं षष्ठं पठामः। छात्रः पाठौ पठतु। छात्रेण पाठौ पठ्येताम्। कारणं किम्? अत्र कर्मपदं प्रथमाविभक्ति मध्ये अस्ति, तद् द्विवचने अस्ति। अतः क्रियापदमपि द्विवचने भवितव्यं। पठ्यतां, पठ्येतां, पठ्यन्ताम्। अतः इदानीं पुनः वदतु। सः अश्वौ पश्यतु। कोऽपि वदति वा? तेन अश्वौ दृश्येताम्। उत्तमम् उत्तमम्। अस्तु, एका भगिनी वदति चेत् पर्याप्तमेव। महोदय, मम एकः सन्देहः अस्ति महोदय। भवन्तः परमां गतिं प्रयान्तु इति वाक्ये प्रयान्तु इति याति इति एव अस्ति तत्र क्रियापदं। परन्तु प्राप्यताम् इति उक्तवान् सः। प्राप्यतां, प्रापय्य, एकनिमिषं। प्राप्यताम् इत्युक्ते अशुद्धं। या धातु अत्र, या एव धातु। आम् आम् आम्। प्राप्यताम् इत्येव मया श्रुतम्। अस्तु, इदानीं वयं शुद्धीकुर्मः। भवती इदानीं वदतु। न जानामि महोदय। याति इति अस्तु, अन्य कोऽपि वदति वा? महोदय, पुस्तके प्रयायतां दत्तं। न, पुस्तकं त्यजतु भगिनी, भवती वदतु। इदानीम् अहं पृच्छामि, भवन्तः परमां गतिं प्रयान्तु, तस्य परिवर्तनं करोतु। प्रयायन्तां शुद्धं वा महोदय? मम तु इदानीं पूर्णवाक्यम् आवश्यकम्। भवद्भिः परमागतिः प्रयायन्तां शुद्धं वा? अशुद्धम्। अन्य कोऽपि वदति वा? भवद्भिः परमागतिः प्रयायताम्। शुद्धं। या धातु, अतः प्रयायताम्। अनन्तरं प्र उपसर्गम् इति कारणात् अत्र योजयतु, अतः प्रयायताम्। इदानीं वदतु भगिनी। महोदय, अत्र गतिः इति स्त्रीलिङ्गपदं वा? परमाम्? आम् आम् आम्, गतिः स्त्रीलिङ्गपदं। परमा इति तस्याः विशेषणं वा? आम् आम्। अतः भवद्भिः परमा गतिः प्रयायताम्। शुद्धम्। अस्तु। गतिः इक्तिन् इति एकः प्रत्ययः। इक्तिन् प्रत्यय योजयित्वा यत् पदं वयं प्राप्नुमः तत् सर्वं स्त्रीलिङ्गे भवति। तत्र अग्रे गच्छामः वा? सेनापति। आचार्य, अर्थं किं? परमागतिं प्रयायतां प्राप्नोतु इति अर्थे। तद् अवगच्छामि। परमागतिम् इत्युक्ते उत्तमा गति। उत्तम परम इत्युक्ते उत्तम। परमा गतिः न उत्तमा गतिः। अस्तु आचार्य। तदेव श्रेष्ठगति, तद् मोक्षप्राप्तिः चिन्तयतु। अस्तु अस्तु आचार्य। अनन्तरं त्वं युद्धं कुरु। त्वया युद्धं क्रियताम्। उत्तमं। त्वया युद्धं क्रियताम्। यूयं लोकसङ्ग्रहं कुरुत।
त्वया लोकसङ्ग्रहः क्रियताम्। अशुद्धम्। अन्य कोऽपि वदति वा? युष्माभिः लोकसङ्ग्रहः क्रियताम्। बहु उत्तमं। त्वं क्षेत्रज्ञं भगवन्तं जानीहि। त्वया क्षेत्रज्ञः भगवान् जानीयुः। युष्माभिः क्षेत्रज्ञ ज्ञायताम् भगवान् जायताम्। पुनः वदतु भगिनी। युष्माभिः कुतः एकनिमिषं, कुतः युष्माभिः भवती प्राप्तवती? त्वया क्षेत्रज्ञ भगवान् न्यायताम्। बहु उत्तमम्। अन्य कोऽपि किमपि ब्रेक् विना वदति वा? अन्य कापि वदति वा? एतदेव वाक्यं। क्षेत्रज्ञः भगवान् न्यायताम्। बहु उत्तमं। यूयं राज्यं पुङ्ध्वम्। युष्माभिः राज्यं भुङ्क्तेताम्। न धातु किं? भुज् धातु अस्ति। भुज्, तदा भुज्यते। पुनः वदतु। युष्माभिः राज्यः भुज्यताम्। राज्यः वा? राज्यं भुज्यताम्। तद् नपुंसकलिङ्गपदं राज्यम्। अतः पुनः वदतु। युष्माभिः राज्यं भुज्यताम्। उत्तमं। भवन्तः देशं सेवन्ताम्। भवद्भिः देशः सेव्यताम्। बहु उत्तमं। यूयं कदापि अधर्मं न कुरुध्वम्। युष्माभिः कदापि अधर्मः न क्रियताम्। बहु उत्तमं। सर्वे मनः अभ्यासेन गृह्णन्तु। सर्वैः मनः अभ्यासेन गृह्यताम्। पुनः वदतु। सर्वैः मनः अभ्यासेन गृह्यताम्। उत्तमं। सर्वे धृतिं विन्दन्तु। सर्वैः धृतिः विन्द्यताम्। विद्यताम्। धातु विद् एव। विद् सत्तायां विद् लाभे। अत्र विद् लाभे इति स्वीकृतं। विद् एव धातु, अतः विद्यताम्। विद् धातु एकस्मिन् गणे सत्तायां भवति, अन्यस्मिन् गणे लाभे इति भवति, किन्तु धातु तु विद् एव, अतः विद्यताम्। विद्यताम्। पुनः वदतु। धृति इति पदस्य अर्थः कः महोदय? धृति, अरे किमपि भवती एक कार्यं करोमि इति चिन्तयति चेत् तत्र धृति तिष्ठति किल। सङ्कल्परीत्या अहं करोमि इति एदृश तीव्र अत्र किं वदामः, दृढता अस्ति वा? दृढता। ओ अस्तु अस्तु, तदेव धृतिः। अहम् एतत् करोमि इति किमपि एक मनोभावः भवति किल, तदेव धृतिः। विन्द इति क्रियापदं नास्ति वा तर्हि? विन्द इति क्रियापदमेव नास्ति। विन्द क्रियापदं तु अस्ति एव, किन्तु इदानीं क्रियापदम् आवश्यकं वा धातु आवश्यकं वा निर्माणार्थं? न महोदय, विन्द्यताम् इति किमर्थं न भवति इति न अवगतं। विद् एव धातु किल। ओ अस्तु। विद् धातु परे यकारः अनन्तरं ते, तदेव नियमः किल। अस्तु महोदय, अस्तु। ओके, सर्वैः धृतिः विद्यताम्। उत्तमम्। अनन्तरं ज्ञानवान् भगवन्तं प्रपद्यताम्। ज्ञानवान् भगवान् प्रप्यताम्। अशुद्धम्। अन्य कोऽपि प्रयत्नं करोति वा? ज्ञानवता भगवान् प्रपद्यताम्। पुनः वदतु भगिनी। ज्ञानवता भगवान् प्रपद्यताम्।
बहु उत्तमं त्वं मम प्रकृतिं विद्धि त्वया मम प्रकृतिः विद्यताम् त्वया मम प्रकृतिः विद्यताम् अत्र विद् जानातु इति अर्थे विद् धातु विद् एव अतः विद्यताम् एव भवति वेद विद्तः वेद भवति अनन्तरं भवन्तः गीतां शृण्वन्तु भवद्भिः गीता श्रूयताम् पुनः वदतु भवद्भिः गीता श्रूयताम् बहु उत्तमं यूयं विश्वमार्यं कुरुध्वं शीघ्रं शीघ्रं वदन्तु वदतु युष्माभिः विश्वमार्यं क्रियताम् विश्वमार्यः विश्वमार्यः द्वितीयाविभक्ति मध्ये विश्वमार्यं भवति अत्र प्रथमाविभक्ति आवश्यकता कारणात् युष्माभिः विश्वमार्यः क्रियताम् एतानि वाक्यानि भावे परिवर्त्यते इदानीं भावे प्रयोगे परिवर्तनं भवति अस्तु इदानीं भावे प्रयोगे इति किं भवति तत्र कर्तृपदं तृतीयविभक्तिं स्वीकरोति भावे प्रयोगे इति कारणात् कर्मपदं न भवति अकर्मक धातु अतः कर्मपदं न भवति कर्मपदं न भवति इति कारणात् क्रियापदं किं करोति प्रथमपुरुषस्य एकवचनरूपमेव स्वीकरोति कारणम् अत्र प्रथमाविभक्ति मध्ये किमपि पदं नास्ति इति कारणात् डिफाल्ट् प्रथमपुरुष एकवचनरूपमेव त्वं मन्मनाः भव त्वया मन्मनसा भूयतां मन्मनाः एकवचनमेव चन्द्रमाः तादृशं मन्मनाः त्वं मन्मनाः भव त्वया मन्मनसा भूयताम् अर्थः कः महोदय मन्मनाः मत् मनः मन्मन स्वबुद्धि युक्तः भवतु अस्तु परेषां बुद्ध्या भवत्याः जीवनं न भवतु अस्तु अतः मत् मनः सन्धिकारणात् मन्मन जाता जगत् विपरिवर्तते वदतु जगता विपरिवृत्यतां वृत् धातु तदेव वर्तते भवति अतः वृत्यताम् उत्तमं कोऽपि अशुचौ नरके न पततु केनापि अशुचौ नरके न पत्यताम् बहु उत्तमं सर्वे ज्ञानवर्धनाय प्रयतन्ताम् सर्वैः वदतु सर्वैः ज्ञानवर्धनाय प्रयत्यताम् उत्तमं कस्यापि कर्मणि शक्तिः न जायताम् शक्तिः इति आसक्तिः तदेव शक्तिः आङ् उपसर्ग तद् नास्ति चेत् शक्तिः भवति आसक्तिः अधिकं वयं जानीमः इदानीं शक्तिः तदेव समानार्थे कस्यापि कर्मणि सकत्या न्यायताम् कस्यापि कर्मणि सक्त्या न जायताम् उत्तमं वयं देशहिताय यतामहे अस्माभिः देशहिताय यत्यताम् बहु उत्तमम् अनन्तरम् इदानीम् अधः दत्तेषु वाक्येषु दोषान् महोदय दशम वाक्यमपि अस्तु संस्कृति प्रवाहकं संस्कृतं विराजताम्
भवती वदतु। संस्कृति प्रवाहकेन संस्कृतं विराज्यताम्। किमर्थम्? संस्कृति प्रवाहकेन संस्कृतेन विराज्यताम्। विराज्यताम्, उत्तमं। कारणं संस्कृति प्रवाहकं संस्कृतम्, अत्र विशेषभावः अस्ति किल। अतः संस्कृति प्रवाहकेन संस्कृतेन, अतः संस्कृतियुक्त संस्कृतं प्रवाहः अस्ति अत्र। अस्तु, इदानीं स्पष्टं? संस्कृति प्रवाहकेन संस्कृतेन विराज्यताम्। इदानीं वाक्ये अशुद्ध पदम् अथवा पदद्वयं वा अथवा पदानि वा सन्ति। अत्र शुद्धीकरणम् आवश्यकम्। उदाहरणम् अधः दत्तेषु वाक्येषु दोषान् परिहरत। उदाहरणं यूयं कर्मणि क्रियन्ताम्, युष्माभिः कर्मणि क्रियन्ताम्, तदेव शुद्धम्। अस्तु, तैः यशः लभताम्। स्वस्तिका भगिनी भवती पूरयतु। तैः यशः लभ्यताम्। उत्तमं। केनापि स्वधर्मं न त्यज्यताम्। केनापि स्वधर्मः न त्यज्यताम्। स्वधर्मः न त्यज्यताम्। केनापि स्वधर्मं न त्यज्यताम्। उक्तं शुद्धं करोतु। केनापि स्वधर्मः न त्यज्यताम्। उत्तमं। युष्माभिः संसारवृक्षस्य फलं न भुञ्जताम्। अनन्तरं वदतु भगिनि। युष्माभिः संसारवृक्षस्य फलं न भुञ्जताम्। भुञ्जताम् भुञ्ज वा? न भुञ्जताम् इति दत्तमस्ति न? भुज्यतामेव किल। पुनः वाक्यं वदतु भगिनि। युष्माभिः संस्कृतवृक्षस्य फलं न भुज्यताम्। समानवृक्षस्य फलं संसारवृक्षस्य फलं न भुज्यताम्। पुनः वदतु। युष्माभिः संसारवृक्षस्य फलं न भुज्यताम्। न भुज्यताम्। बहु उत्तमम्। अग्रे सर्वैः आत्मना आत्मानम् उद्रियताम्। महोदय चतुर्थः अभ्यासः अष्टमः वाक्यः कस्यापि कर्मणि शक्तिः न जायताम्। शक्तिः इत्युक्ते आसक्तिः, प्रियं, किन्तु सत्या भवितुमर्हति, शक्तिः न जायताम्। शक्त्या, शक्ति स्त्रीलिङ्गपदं किल, तस्य तृतीया भक्ति आवश्यकं किल। अस्तु महोदय, धन्यवादः। कस्यापि कर्मणि शक्त्या न जायताम्। शक्तिः इदानीम् अत्र कर्ता। शक्तिः न जायताम्, शक्त्या न जायताम्। अत्र तु परिवर्तनं न भवति। तेन कारणेन समानरूपं स्वीकरोति। समानरूपं परिवर्तनं भवति किन्तु समानरूपं स्वीकरोति। अस्तु महोदय, अत्र युष्माभिः संसारवृक्षस्य फलं न भुञ्जताम् इति अस्ति किल, तत्र भुज् धातु एव भुञ्जताम् इति परिवर्तनं भवति वा? तत्र रूपं भुज् धातु एव एकैक रूपं स्वीकरोति किल। भुज् भुज्यताम्, भुञ्जताम् इति अत्र दत्तमस्ति। दोषः भगिनी, तत्र दोषः अस्ति। परिष्कारं करोतु इति अत्र उपरि दत्तं किल। अस्तु अस्तु। अतः दत्तेषु वाक्येषु दोषान् परिहरत। अस्तु महोदय, अस्तु अस्तु। अत्र वयं परिष्कारं कुर्मः। अतः एव भुञ्जताम् अशुद्धं, भुज्यतां शुद्धम्। सर्वैः आत्मना आत्मानम् उद्रियताम्। वदतु। सर्वैः
आत्मना आत्मा उद्रियताम्। बहु शुद्धं। सर्वैः आत्मना आत्मा उद्रियताम्। आत्मानं तद् द्वितीयाविभक्तिमध्ये अस्ति, तस्य इदानीं तत्र परिवर्तनं करणीयम्। आत्मा एव, केन कारणेन एतत् सर्वम् अत्र कर्मणि प्रयोगे एव अस्ति। अत्र एकपदं दोषेण अत्र लिखितमस्ति। आत्मानम् अशुद्धम्, आत्मा एव प्रथमाविभक्तिमध्ये एव भवितव्यम्। अतः सर्वैः आत्मना आत्मा उद्रियताम्। अत्र एकवारं वयं पश्यामः चेत् कुत्र दोषः भवति इति वयं द्रष्टुं शक्नुमः। भवद्भिः श्रेयः आप्नुताम्। भवद्भिः श्रेयः आप्यताम्। बहु उत्तमम्। अनन्तरं योधैः विजयं प्राप्यताम्। योधैः विजयः प्राप्यताम्। भारतस्य यशः वृद्ध्यताम्। भारतस्य यशसा विद्यताम्। यशसा पूर्णवाक्यं वदतु भगिनि। भारतस्य यशसा वृद्ध्यताम्। बहु उत्तमं। भवन्तः तान् वीक्ष्यन्ताम्। महोदय, यशसा इति उक्तवती किल, यशसा तृतीय विभक्ति किल महोदय? आम्। भारतस्य यशसा, भारतस्य अपि तत्र भवति वा? भारतस्य यशसा षष्टि, न एकनिमिषं, भारतस्य षष्टि, तत्र अस्माभिः किमपि न करणीयम्। इदानीं यशः अत्र यशसा भवितव्यं किल? तर्हि यशसा भवति चेत् भारतम् इत्येव भवति न महोदय? भारतं यशसा वृद्ध्यताम्। केन कारणेन? भारतस्य अपि उक्त्वा यशसा अत्र भगिनी शृणोतु, एतद् वाक्यं भावे प्रयोगे अस्ति। अतः भावे प्रयोगे कर्तृपदं भवति, कर्मपदं न भवति, क्रियापदं भवति। कर्तृपदं तृतीयाविभक्तिमध्ये एव भवति। अनन्तरं यत् षष्टि तो शेषे षष्टि, तत् षष्टि षष्टि एव तिष्ठति किल, तस्य किं करणीयं? तस्य परिवर्तनं न करणीयं किल? षष्टि तो विशेष्य भावः नास्ति, षष्टि षष्टि एव। बालकस्य माता किमपि अत्र विशेष्य भावः अस्ति वा? अस्तु महोदय, अस्तु, धन्यवादः। पुनः पुनः अभ्यासं करोति चेत् सम्यक् तिष्ठति। एतत् सर्वं मैथमेटिक्स् इव। अत्र भावे प्रयोगे कर्तृपदं भवति, अनन्तरं क्रियापदं भवति, कर्मपदं न भवति। कर्मपदं न भवति इति कारणात् प्रथमाविभक्तिमध्ये किमपि पदं न भवति। अनन्तरं कर्तृपदं तृतीयाविभक्तिं स्वीकरोति, अतः तस्य विशेषणमपि तृतीयाविभक्तिः भवति। किन्तु विशेषणं नास्ति, तद् सम्बन्धविषये सूचना भवति चेत् तत्र षष्टि एव सम्बन्धे, अतः षष्टि एव भवति। अतः कोऽपि एतत् शुद्धवाक्यं वदति वा? दशमवाक्यं किं? शीघ्रं। भारतस्य यशसा वृद्ध्यताम्। भारतस्य यशसा वृद्ध्यतां, शुद्धम्। इदानीं भवती किं वदति भगिनि? एतत् वाक्यं मम मनसा चिन्त्यताम्। मम मनसा चिन्त्यताम्। एतदपि शुद्धं न? शुद्धमेव किल? अग्रे मम तस्य परिवर्तनं न भवति भगिनि। अस्तु अस्तु। मम तु षष्टि, सर्वदा स्मरतु। षष्ठी वा सप्तमी वा अनन्तरं पञ्चमी वा, एतेषां परिवर्तनं न भवति। अस्तु, इदानीं वयम् अग्रिमषष्ठः अत्र पाठनं विना वयं पूरयितुं न शक्नुमः। अतः वयं किं कुर्मः, इदानीं पाठं पठामः। सर्वे पुस्तकम् उद्घाटयन्तु। पुटसङ्ख्या 134। भीष्म एवापि रक्ष्यताम् शीर्षकं। कर्मणि भावे प्रयोगः लोट् लकारः। अत्र लोट् कर्मणि लोट् अपि अस्ति, भावे लोट् अपि अस्ति। इदानीं पृथक् पृथक् नास्ति। अस्मिन् पाठे द्वयोः विषये वाक्यानि सन्ति।
आचार्य प्रणामः कृपया उत्तीयताम् शीघ्रं समुत्तीयताम् सूर्योदयः समासन्नः सूर्योदयः अभवत् आसन्नः वत्स अत्र दुर्योधनः द्रोणः अन्य भीष्म कर्ण इति अस्माकं पात्राणि सन्ति वत्स भवता सावधानेन भूयताम् त्वरया किमपि न क्रियताम् गुरुवर्य कथं मया सावधानेन भूयताम् आतङ्कवता मया किमपि क्रियतामेव खलु मम हृदये आतङ्कः अस्ति किम् अस्ति ट्रबल् अस्ति आतङ्कवादी इति वदामि किल इदानीं शान्त्या न तिष्ठति मम मनः अतः आतङ्कवता मया किमपि क्रियतामेव खलु वत्स जानामि भवतः परिस्थितिं वत्सेन दुःशासनेन अपि सन्निहितेन भूयतां खलु दुःशासनः उपस्थितः एव अस्ति एषः वत्सः दुःशासनः उपस्थितः एव अस्ति आचार्येण दृष्टवान् इदानीं दुर्योधनः वदति अत्र समीपे एव दुःशासनः अपि अस्ति इति दुःशासनः आचार्य वन्दे आदिश्यताम् आदेशं करोतु आज्ञां करोतु आदिश्यतां दुर्योधनः वदति अनन्तरं किं क्रियताम् इति श्रूयताम् प्रथमं सर्वसैन्याधिपः सर्वसेना संरक्षकः भीष्म पितामहः प्रबोध्यताम् अधिपः इत्युक्ते राजा अथवा अधिपः इत्युक्ते नायकः अधिपः शासकः अधिपः अत्र सर्वं भीष्म पितामहस्य सर्वं विशेषणं सर्वसैन्याधिपः सर्वसेना संरक्षकः भीष्म पितामहः प्रबोध्यताम् अस्तु तत्र भवतां स्नान अनुष्ठानादिकं शीघ्रं परिसमाप्यताम् तत्र भवतः साहाय्यार्थं दुःशासनेन अत्र एव स्थीयताम् वत्स भवता अत्र एव भूयताम् अनुष्ठानानन्तरम् आचार्यः रणक्षेत्रम् आनीयताम् दुःशासनः अस्तु वत्स ततः पूर्वं भवता गत्वा कर्णः उच्यतां मम पूर्व सूचनानुसारं व्यूहः विरच्यताम् इति व्यूहः विरच्यताम् इति अश्वाः गजाः रथाः पदातयः इन्फेंट्री बहुवचने पदातिः पद्भ्याम् अतति इति पदातिः पद्भ्याम् अत् गतौ अत् धातु अतति भवति अतः पद्भ्याम् अतति इति पदातिः अनन्तरं सैनिकाः अपि भवन्ति पदातिः इति इन्फेंट्री इति वयम् अवगन्तुं शक्नुमः पदातयः सर्वे सैनिकाः च यथास्थानं स्थाप्यन्ताम् अत्र पदातयः रथाः गजाः अश्वाः बहुवचने सन्ति इति कारणात् स्थाप्यन्तां बहुवचने अस्ति अहम् अनन्तरं तत्रैव दृश्यै इति अहं दृश्यै यदि अपेक्ष्यते भवान् एव स्वयं साहाय्यकत्वेन स्वीक्रियताम् इति च भवान् तो राजा भवान् अपि किमपि उत्तरदायित्वं स्वीकरोतु इति द्रोणः दुर्योधनम् उक्तवान् अस्तु इति गतः सर्वे गच्छन्ति अनन्तरं सर्वे भीष्मः द्रोणः कर्णः कृपः दुर्योधनः दुःशासनस्य रणाङ्गणे स्थिताः आचार्य प्रणमामि कर्णः वत्स
यशोवता समेद्यताम् एद्यताम् समेद्यताम् सम उपसर्गः एषः भवतु इति अर्थे। आचार्य ममपि एषः नमस्कारः भीष्मः वदति। द्रोणः पितामह मया एव ननु भवान् अभिवाद्यताम् अभिवादनम् अभिवाद्यताम् भीष्मः मया एव अभिवाद्यतां द्वयोः मध्ये अहं भवन्तं नमामि अनन्तरं सः वदति अहं भवन्तं नमामि इति अभिवाद्यतां मया एव अभिवाद्यताम् अथवा आवाभ्याम् आवाम् अन्योन्यम् अस्तु आवाभ्यां परस्परं हस्ताः गृह्ण्यन्ताम् अस्तु हस्ताः अथ गृह्ण्यन्ताम् आचार्य आगम्यताम् अत्र प्रियमित्रेण कर्णेन भवतः सूचनाम् अनुसृत्य व्यूहः रचितः इदानीं वीक्ष्यताम् महाशय रथाः यत्र स्थाप्यन्ताम् इति सूचिताः तत्र स्थापिताः इमे गजाः इमे अश्वाः अयम् इमौ इमे पुल्लिङ्गे अतः इमे गजाः इमे अश्वाः एते पदातयः च अवलोक्यन्ताम् अस्तु व्यूहपत्रं पठ्यताम् मम उत्तरीयं किञ्चित् उन्नीयताम् उत्तरीयं मम उत्तरीयं किञ्चित् उन्नीयताम् आचार्य तव धीमता शिष्येन दृष्टुद्युम्नेन व्यूढा चमूः चमूः स्त्रीलिङ्गपदम् अतः व्यूढा चमूः दृश्यताम् अत्र महेश्वासाः शूराः भीमार्जुनसमाः सन्ति सखे परेषां विषये चिन्ता त्यजतां भवता अस्माकं जनाः नायकाः गण्यन्ताम् द्विजोत्तम मम सैन्यस्य नायकाः एते द्विजोत्तम इत्युक्ते अत्र द्रोणः सः ब्राह्मणः इति कारणात् द्विजोत्तमः इति सम्बोधनं भवति अत्र द्विजोत्तम अस्तु श्राव्यन्तां भवान् भीष्मः कृपः अश्वत्थामा विकर्णः भूरिश्रवाः भूरिश्रवाः एकवचनमेव भूरिश्रवाः एते कर्णादयः अन्ये अपि मदर्थे त्यक्तजीविताः इति दुर्योधनः यदा वाक्यं न समापितवान् तदा भीष्मः मध्ये वदति प्रतिहतम् अमङ्गलं किमर्थं त्यक्तजीविताः इति अमङ्गलवाक्यं वदति पदं वदति प्रतिहतम् अमङ्गलं जीवितानि न त्यज्यन्तां जीवितानि न त्यज्यन्तां जीवनं रक्षितं भवतु आचार्य अनेन भीष्माभिरक्षितेन अस्माकं बलेन पर्याप्तेन न भूयते तेन भीमाभिरक्षितेन पाण्डवानां सैन्येन पर्याप्तेन भूयते इति मन्ये अनेन भीष्माभिरक्षितेन रक्षितेन अस्माकं बलेन पर्याप्तेन न भूयते अनन्तरं तेन भीमाभिरक्षितेन पाण्डवानां सैन्येन पर्याप्तेन भूयते इति मन्ये सर्वम् अस्माकं श्लोकतः उद्धृतं वत्स सातङ्ककृतयेन भवता अवाच्यम् उच्यते भीष्मः वदति अवाच्यं युधिष्ठिरः न वदतु इति वदति कारणं भवतः हृदये इदानीम् आतङ्कः अस्ति इति कारणात् अस्माकं बलं न्यूनं तेषां बलम् अधिकम् इति सर्वं चिन्तयति इति वदति दुर्योधनः आचार्य एतेन वृद्धेन पितामहेन किमपि चिन्त्यतां नाम सः उक्तवान् किल
अशुद्धवाक्यम् ईदृशम् अमङ्गलवाक्यं न वदतु इति अतः तस्य किञ्चित् कोपः जातः भवद्भिः सर्वैः यथाभागं यथास्थानम् अवस्थितैः भूयताम् इति दुर्योधनः राजा किल सः उक्तवान् द्रोणः वत्स भीष्मस्य रक्षणमेव अस्माकं मुख्यम् इदानीं तत्र द्रोणः वदति भीष्मः अस्माकं मुख्यः इति दुर्योधनः अस्तु अयं भीष्मः एव सर्वैः अभिरक्ष्यताम् भीष्मः वत्स मा भीयताम् भीतिः मास्तु मा भीयताम् अहं खलु भीष्मः नाम्ना क्रियया च भीष्मः इत्युक्ते भीतिं जनयति इति भीष्मः मम क्रिया द्वारा अपि अहं भीतिं जनयामि मम नाम्ना अपि भीतिः इति जनाः अवगच्छन्ति यत् वदति दृश्यतां श्रूयतां च इति सः असन् शङ्कं दमति भीष्मः सर्वे भीष्मः अभिरक्ष्यताम् भीष्मः अभिरक्ष्यताम् भीष्मेन जीयताम् इदानीं नाटकं समाप्तम् अत्र लघुपदानि एव किन्तु वाक्यशैली अस्माकं परिचये नास्ति कारणं वयं यावत्पर्यन्तं कर्तरिवाक्यानि एव वयं लिखितवन्तः श्रुतवन्तः अस्माकम् अभ्यासः इदानीं कर्मणि भावे वाक्येषु इदानीमेव अभ्यासः चलति इति कारणात् किञ्चित् भ्रमणं भवितुम् अर्हति किन्तु अस्माभिः ज्ञातव्यं केवलम् अहं कर्तरि समर्थः इत्येव न भवतु अहं कर्तरि समर्थः अथवा समर्थः अहं कर्मणि समर्थः अहं भावे समर्थः इति भवितव्यम् अतः मन्दं मन्दम् अभ्यासं कुर्वन्ति चेत् कष्टाय न भवति अत्र किमपि कठिनपदम् इति किमपि नास्ति शैली एव भिन्ना कर्तरि शैली नास्ति कर्मणि भावे शैली इदानीं किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु आचार्य प्रबोध्यताम् अर्थं किम् इदानीं निद्रां करोति चेत् किं करोति तदेव प्रबोध्यताम् अवेकन् हिम् अस्तु अस्तु बुद्ध धातु अनन्तरं पूर्वस्मिन् पुटे यत्र अश्वाः गजाः रथाः पदादयः तेषां विषये वदन् अस्ति किल द्रोणः तत्र एकं वाक्यमस्ति सर्वे सैनिकाः च यथास्थानं स्थाप्यन्ताम् इति तत्र स्थापयन्ताम् इति एव आगन्तव्यं किल तत् कर्तरि प्रयोगः किल किमर्थं कर्मणि एव सैनिकाः अनन्तरं रथाः सर्वैः सैनिकैः च यथास्थानं स्थाप्यताम् इति भवितव्यं न भगिनि अत्र कर्मपदमेव किल सैनिकाः कर्मपदम् इदानीं प्रथमाविभक्तिमध्ये अस्ति पदादयः कर्मपदं प्रथमाविभक्तिमध्ये अस्ति रथाः कर्मपदं सर्वं कर्मपदं तत्र तृतीयविभक्तिमध्ये किमपि नास्ति वा अध्याहृतं भवितुम् अर्हति युष्माभिः योजयतु श्राव्यन्ताम् इत्युक्ते श्रूयतां तस्य निच् श्राव्यताम् श्राव्यन्ताम् अतः बहुवचने श्राव्यन्ताम् निजन्तम् आम् अस्तु अस्तु आचार्य महोदय उन्नीयताम् इत्युक्ते किम् उन्नयति उन्नीयताम् उत्तरीयम् अधः पतितम् अधः आगतम् उन्नीयतां मम उत्तरीयम् उन्नीयताम् अस्तु बालकेन उन्नीयताम् अस्तु अनन्तरं महोदय सातङ्गक हृदयेन आतङ्क सः आतङ्क सन्धि एतत् समस्तपदमिति कारणात् सातङ्गः इति अभवत् सः आतङ्क सातङ्ग आतङ्कवादी आतङ्क इत्युक्ते ट्रबल्ड् धन्यवादः
यदा समस्तपदं भवति तदा कुत्रचित् टिङ्करिङ्ग् भवति। अहं टिङ्करिङ्ग् इति वदामि चेत् अन्य पण्डिताः कुप्यन्ति। लघुपरिष्कारः। अस्तु, वयम् अग्रे इदानीम् अभ्यासं कुर्मः। अत्र एकः अभ्यासः अस्ति किल, तत्र गच्छामः। एतानि कर्तरिवाक्यानि यतोदाहरणं कर्मणि भावे वा परिवर्त्य वदत। भवद्भिः पाठ आरम्भे पठिते सम्भाषणे तानि एव वाक्यानि सन्ति। तस्मात् वाक्यानि उद्धृतानि। अतः एव वयम् इदानीं पठित्वा अत्र आगताः इति कारणात् मनसि तिष्ठति। वयं शीघ्रम् एतत् कर्तुं शक्नुमः। उदाहरणार्थं भवन्तः भीष्मम् अभिरक्षन्तु। भवद्भिः भीष्मः अभिरक्ष्यताम्। अत्र एक कर्तरिवाक्यम् अस्ति, अन्य एक कर्मणि वाक्यम् अस्ति। एतानि कर्तरिवाक्यानि यथोदाहरणं कर्मणि भावे वा परिवर्त्य वदत। इदानीम् अत्र अभ्यासे कर्तरिवाक्यानि दत्तानि। अस्माभिः किं करणीयं? तेषां कर्मणि परिवर्तनं करणीयम्। उदाहरणार्थं भवन्तः भीष्मम् अभिरक्षन्तु, भवद्भिः भीष्मः अभिरक्ष्यताम्। कृपया भवान् उत्तिष्ठतु। कोऽपि वदति वा? कृपया भवता उत्थीयताम्। उत्तमं। वत्सः दुःशासनः सन्निहितः भवतु। वदतु। वत्सः वत्सेन, दुःशासनः दुःशासनेन, सन्निहितः भूयताम्। पुनः सन्निहितेन, भूयताम्। पुनः वदतु पूर्णवाक्यं। वत्सेन दुःशासनेन सन्निहितेन भूयताम्। अत्र एतत् सर्वं तृतीयाविभक्ति कर्तृपदम् इति कारणात् तृतीयाविभक्ति मध्ये परिवर्तनं करणीयम्। अनन्तरं वत्सः दुःशासनः सन्निहिते सर्वं परस्परसम्बन्धः अस्ति। एतत् विशेष्यभावः अस्ति। अतः सर्वेषां परिवर्तनं करणीयमेव। भवन्तः स्नान अनुष्ठानादिकं शीघ्रं परिसमापयन्तु। कोऽपि वदति वा? प्रयत्नं करोमि। तत्र भवता अशुद्धम्। अत्र भवन्तः अस्ति किल? भवद्भिः इति भविष्यति। भवद्भिः वदतु। अस्तु। भवद्भिः स्नानानु अनुष्ठादिकं शीघ्रं परिसमाप्यताम्। सम्यक्, परिसमाप्यताम्। उत्तमं। भवान् अत्र भवतु। महोदय अत्र शीघ्रं वा शीघ्रेण वा महोदय? न, शीघ्रम् एकः समस्तपद, एतद् अव्ययम्। धन्यवादः। अस्तु। अनन्तरं भवान् अत्र भवतु। भवद्भिः अत्र एव भूयताम्। किमर्थं भवती सर्वं परिवर्तनम् एव कुत्र अस्ति अत्र? अनन्तरं भवद्भिः कथम् आगतं? भवान् भवद्भिः भवति वा? भवद्भिः भवान् एकवचने अस्ति किल? भवता अत्र एव भूयताम्। एव अस्ति वा अत्र वाक्ये? अस्ति महोदय, अत्र एव। अस्तु, अत्र मम पुस्तके नास्ति। अत्र एव भूयताम्। अस्तु। भवन्तः अश्वानि रथानि पदानीं सर्वाणि सैनिकानि च यथास्थानं स्थापयन्तु। बृहत् अस्ति, कोऽपि करोति वा? भवद्भिः अश्वाः रथाः भवान् उक्तवान् किल? पदातयः सर्वे
सर्वे सैनिकाः च यथास्थानं स्थाप्यताम्। समीपे अस्ति, एकः लघुदोषः अस्ति। क्रियापदे स्थाप्यन्ताम्। स्थाप्यन्तां केन कारणेन अत्र सर्वे बहु सन्ति किल। अस्तु महोदय, धन्यवादः। स्थाप्यन्तां कोऽपि पुनः वदति वा? भवद्भिः एकनिमिषं। भवद्भिः अश्वाः रथाः पदातयः सर्वे सैनिकाः च यथास्थानं स्थाप्यन्ताम्। बहु उत्तमं। भीष्माभिरक्षितम् अस्माकं सैन्यं पर्याप्तं न भवति। भीष्माभिरक्षितम् अस्माकं सैन्येन अशुद्धं। पुनः चिन्तयतु, अन्य कोऽपि वदति वा? चिन्तयतु भगिनी। भीष्माभिरक्षितेन उत्तमं। भीष्माभिरक्षितेन अस्माकं सैन्येन पर्याप्तेन भवति महोदय। पर्याप्तेन न भूयते। भीष्माभिरक्षितेन अस्माकं सैन्येन पर्याप्तेन न भवति अस्ति महोदय, भूयते एव अस्ति। अस्तु, अत्र लोट् न दत्तं, लट् मध्ये अस्ति कारणात् लट् न भूयते, शुद्धं न भूयते। सम्यक् सम्यक् सम्यक्। अत्र पाठः लोट् कारणात् चिन्तितं लोट् आवश्यकम् इति। अत्र लोट् न दत्तम् इति कारणात् तत्र लोट् न कुर्मः। लोट् कुर्मः चेदपि अत्र किमपि दोषः नास्ति, किन्तु भवती लट् मध्ये अस्ति इति कारणात् लट् कुर्मः। वदतु भगिनि। तत्र अत्र पर्याप्तम् इति पदम् अव्ययं न भवति वा महोदय? पर्याप्तः बट् पर्याप्तेन इति एव भगिनी उक्तवती किल। पर्याप्तेन उत्तमेव किल, तृतीयाविभक्ति आवश्यकं किल। अस्तु महोदय, भ्रमणम् एव अस्ति महोदय। अस्तु महोदय, अभ्यासं करणीयमस्ति। सैन्यं पर्याप्तं, सैन्यं भवति। अत्र सैन्यं कर्तृपदम्। अस्तु, पर्याप्तं सैन्यं विशेष्य भावः अस्ति, अतः तदपि प्रथमाविभक्ति मध्ये अस्ति। इदानीं तृतीयाविभक्ति मध्ये परिवर्तनं करणीयं किल। अस्तु महोदय। परन्तु भीष्माभिरक्षितं किमर्थं परिवर्तनं करणीयं? सैन्यं तस्य विशेषणं भीष्माभिरक्षितं। कस्य सैन्यस्य विशेषणं वा? सैन्यस्य विशेषणं भीष्माभिरक्षितं सैन्यम्। अस्माकं निष्कासयतु, अनन्तरं सम्यक् दृश्यते किल। भीष्माभिरक्षितं सैन्यं पर्याप्तं न भवति। सैन्यं पर्याप्तं, पुनः अत्र विशेष्य भावः अस्ति। अतः सर्वम् इदानीं प्रथमाविभक्ति मध्ये एव अस्ति। भीष्माभिरक्षितं प्रथमाविभक्ति मध्ये अस्ति। सैन्यं केन कारणेन भीष्माभिरक्षितं? सैन्यं नपुंसकलिङ्गपदम् इति कारणात् तत्र भीष्माभिरक्षितं नपुंसकलिङ्गे अस्ति। पर्याप्तमपि तदा तेन कारणेनैव अत्र तृतीय यद् नपुंसकलिङ्गे अस्ति। पर्याप्तः, पर्याप्तः विशेषणपदम्, अतः पर्याप्तः, पर्याप्ता, पर्याप्तम्। ओदनं पर्याप्तं, पायसं पर्याप्तम्, अनन्तरम् अन्य किमपि अवलेहः पर्याप्तः। अतः अत्र पर्याप्तम् इति पदं विशेषणभावं स्वीकरोति, अव्ययः नास्ति, अव्ययं नास्ति। केन उक्तं पर्याप्तम् अव्ययम् इति? नो, मम सन्देहः महोदय, मम सन्देहः एव। सर्वपदानि अव्ययपदानि भवन्ति, अस्माकं सुलभं भवति, किन्तु तादृशं नास्ति।
अस्तु महोदय अस्तु अस्तु इदानीम् अवगतम् इट्स् एडजेक्टिव् अस्तु महोदय अस्तु अस्तु अवगतम् अवगतम् अस्तु भवन्तः सर्वे यथास्थानम् उपस्थिताः भवन्तु कोऽपि वदति वा भवद्भिः सर्वैः यथास्थानं भूयताम् भूयताम् अन्य भवद्भिः सर्वैः यथास्थानं अत्र उपस्थिताः इति एकं पदमस्ति किल उपस्थितैः तद् वक्तव्यं किल उपस्थितैः भूयताम् पुनः वदतु भवद्भिः सर्वैः यथास्थानम् अवस्थितैः भूयताम् उपस्थितैः भूयताम् अहं वदामि भवद्भिः सर्वैः यथास्थानम् उपस्थितैः भूयताम् भीष्मः जयतु महोदय अत्र उपस्थिताः अपि विशेषणं भावम् अस्ति वा उपस्थिताः भवन्तु अत्र कर्तृपदं किल अस्तु अस्तु महोदय उपस्थिताः भवन्तु अनन्तरं भवन्तः के उपस्थिताः भवन्तः तत्र सम्बन्धः अस्ति सर्वे सर्वम् अत्र विशेषणविशेषभावः अस्ति किल भवन्तः सर्वे उपस्थिताः भवन्तु अस्तु महोदय धन्यवादः भीष्मः जयतु भीष्मेण जीयताम् बहु शुद्धम् उत्तमं भवान् परेषां विषये चिन्तां त्यजतु कोऽपि वदति वा भवता परेषां विषये चिन्ता त्यजताम् त्यजतां नास्ति त्यज्यताम् त्यज्यताम् त्यज्य धातु त्यज्यताम् त्यज्यताम् पुनः वदतु भवता परेषां विषये चिन्ता त्यज्यताम् उत्तमं भवान् व्यूहपत्रं पठतु भवता व्यूहपत्रः पठ्यताम् पत्रं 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 नपुंसकलिङ्गं क्षम्यताम् पुनः वदतु भवता व्यूहपत्रं पठ्यताम् पठ्यताम् उत्तमम् अनन्तरं भवान् समेधताम् भवता एदताम् समेध्यताम् समेध्यताम् समेध्यतां पुनः वदतु भवता समेध्यताम् उत्तमं भवान् सावधानेन भवतु भवता अन्य कोऽपि वदतु पर्यायरीत्या सर्वे वदन्तु सावधानेन भूयताम् धीमान् शिष्यः दृष्टुद्युम्नः व्यूढां चमूं पश्यतु कोऽपि वदति वा धीमता शिष्येन दृष्टुद्युम्नेन व्यूढाः चमूः दृश्यताम् किमर्थं व्यूढाः व्यूढा चमूः दृश्यताम् उत्तमं पुनः एकवारं वदति वा धीमता शिष्येन दृष्ट्यद्युम्नेन व्यूढा चमूः दृश्यताम् उत्तमं मम उत्तरीयं किञ्चित् उन्नयतु अत्र कर्तृपदमेव नास्ति महोदय मम एकनिमिषं तिष्ठतु मम उत्तरीयं किञ्चित् उन्नयतु अहं वदामि वा मम उत्तरीयं किञ्चित् उन्नीयताम् शुद्धमेव कर्तृपदं नास्ति वा
कर्तरिपदं भवान् इति नास्ति किल भवान् मम उत्तरीयं किञ्चित् उन्नयतु इति भवान् नास्ति अस्तु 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 मम उत्तरीयं किञ्चित् अस्तु अस्तु तत् सर्वं भ्रमणं कार्यते न उक्तं चेत् न उक्तमेव तद् भवान् भवतु भवती भवतु राजा भवतु दुर्योधनः भवतु कृपः भवतु कोऽपि भवतु मम उत्तरीयं किञ्चित् उन्नयतु मम उत्तरीयम् उन्नीयताम् अनन्तरं भवन्तः आचार्यं रणक्षेत्रम् आनयन्तु कोऽपि वदति वा भवन्तः आचार्यं रणक्षेत्रम् आनयन्तु भवद्भिः आचार्यः रणक्षेत्रम् आनीयताम् पुनः वदतु भवद्भिः आचार्यः रणक्षेत्रम् आनीयताम् आनीयताम् नी धातु आनीयताम् अतः आङ् उपसर्गः आनीयताम् भवान् अत्र भवतु भवता अत्र भूयताम् बहु उत्तमम् इदानीम् अभ्यासः समाप्तः अत्र सप्तम मध्ये एतद् गीतम् उच्चैः पठत अत्र प्रयुक्तानि कर्मणि भावे लोट् लकार रूपाणि जानीत सादरं समीयताम् अहं तो गायकः नास्मि तथापि अहं पठामि सादरं समीयतां वन्दना विधीयतां श्रद्धया स्वमातृभूसमर्चना विधीयताम् आपदो वदन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा धीरता न हीयतां वीरता विधीयतां निर्भयेन चेतसा पदं पुरो निधीयतां सादरं समीयतां वन्दना विधीयतां श्रद्धया स्वमातृभूसमर्चना विधीयतां प्राणदायिनीयं त्राणदायिनीयं शक्तिमुक्तिभक्तिदा सुधाप्रदायिनीयं एतदीय वन्दने सेवनेऽभिनन्दने साभिमानमात्मनो जीवनं प्रतीयतां सादरं समीयतां वन्दना विधीयतां श्रद्धया स्वमातृभूसमर्चना विधीयताम् अहं पठितवान् अस्माकं गायकः अथवा गायिका रागसहितम् एतत् गायति चेत् बहु सम्यक् भवति अत्र पश्यतु सादरं समीय ईयताम् इत्युक्ते इच्छा इच्छा एव ईय सादरम् इच्छतां वन्दना विधीय वन्दना विधीयतां तदेव भवतु नियमः भवतु विधीयताम् अनन्तरं श्रद्धया स्वमातृ समर्चना विधीयताम् समर्चना अर्चना श्रद्धया भवतु अर्चनां करोतु तदेव विधिः भवतु अनन्तरम् आपदो भवन्तु वा विद्युते लसन्तु वा आपद् कष्टं भवन्तु विद्युतो लसन्तु वा विद्युत् मिन्नल् लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा आयुधानि अनन्तरं भूरि भूरि इत्युक्ते बहु अधिकं तदेव विवाहसमये भूरि भूरि इति वदामः बहु अधिकं यथेष्टं दातव्यम् अतः आयुधानि भूरिशोऽपि मस्तके पतन्तु वा किमपि भवतु धीरता न हीयताम् अत्र हा हीयताम् अत्र हा धातु तदेव ही भवति हा इत्युक्ते त्यागे वयं दृष्टवन्तः धीरता न त्यज्यताम् अनन्तरं वीरता वीरः भवतु वीरता विधीयताम् तद् अस्माकम् आचरणे भवतु निर्भयेन चेतसा पदं पुरो निधानं स्थापयतु भयं विना निर्भयेन भयेन विना अथवा भयं विना चेतसा बुद्ध्या पदं पुरो निधीयतां प्राणदायिनीयं त्राणदायिनीयं प्राणदायिनी भूमि चिन्तयतु प्राणदायिनी अथवा ईश्वरी अम्बाळ् यत्किमपि भवतु प्राणं प्राण ददाति इति प्राणदायिनी इयं स्त्रीलिङ्गपदम् इति कारणात् इयं बालिका इयं प्राणदायिनी इयं त्राणदायिनी इयं त्राण शक्ति मुक्ति भक्ति ददाति इति शक्ति मुक्ति भक्ति सर्वं ददाति सुधा प्रदायिनी इयं सुधा मीन्स् अमृतं
एतदीय वन्दने सेवने अभिनन्दने वन्दनं सेवनं सर्वं स्वाभिमानमात्मनो जीवनं प्रतीयतां जीवनं दद्मः अत्र भूमिरक्षणम् इति अर्थे भूमादेव्याः कृते श्लोकः एषः श्लोकः अस्तु अत्र वासुदेव द्विवेदी शास्त्री पंडितेन रचितं गीतम् अस्तु अनन्तरम् अत्र पश्यामः आचार्य प्राणदायिनी इत्युक्ते प्राण ददाति इति दायिनी इत्युक्ते ददाति इति दायिनी भूमि अस्ति भूमि नास्ति चेत् अस्माकं प्राणः कुतः मिलति भूमि मध्ये एव वायुः अस्ति किल अतः प्राणदायिनी त्राण इत्युक्ते रक्षणं वा त्रा रक्षणम् अस्माकं रक्षणं सा रक्षणं करोति किल भूकम्पः भवति अस्माकं एतत् किं भवति नष्टं भवति अस्माकं रक्षणं करोति अस्माकं कृते तद् सर्वं सस्यानि ददाति भोजनं मिलति सर्वं मिलति सा एव अस्माकं रक्षणं करोति इति कारणात् रक्षणदायिनी आचार्य पदं पुरो निधीयताम् अग्रे एकपदं स्थापयतु निधि तदेव निधि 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 निर्वहणम् इति वदन्ति किल स्थापयतु इति अर्थे डेपासिट् अस्तु अस्तु धन्यवादः आचार्य लसन्तु इत्युक्ते लसति संस्कृतं लसतु लेट् इट् बी ब्राइट धन्यवादः आचार्य लस्टर् आङ्ग्लपदं कुतः आगतं लस्टर् लस् धातुतः लस्टर् आगतम् आङ्ग्लपदानि बहूनि पदानि वयं पश्यामः चेत् पृष्ठभागे संस्कृतपदमस्ति संस्कृत धातुः अस्ति लस् धातु तदेव लस्टर् इति ते आङ्ग्लपदं वदन्ति लस्टर् ज्वलति अस्माकं संस्कृतपदं ज्वलति तदेव ज्वल् ज्वेल्लरी केन कारणेन ज्वलति इति कारणात् ज्वेल्लरी अश्वत्थामा इति पदस्य प्रातिपदिकं किं कस्य अश्वत्थामा अश्वत्थामन् नकारान्त राजन् राजा अश्वत्थामन् अस्तु अन्ये किमपि सन्देहः अस्ति वा अस्तु सन्देहः नास्ति चेत् बहु उत्तमम् अद्य वयं लोट् समापितवन्तः पुनः पुनः अभ्यासः करणीयः अभ्यासेन विना सर्वं क्लौड् मध्ये तिष्ठति अतः प्रेसिपिटेशन् न भवति अतः अस्माभिः पुनः पुनः अभ्यासः करणीयः लघु लघु वाक्यानि स्वीकृत्य अत्र यदा वयं कुर्मः तदा एव एतद् झटिति झटिति स्फुरति नो चेत् अरे क्याल्कुलेशन् एव कर्तरीपदमध्ये पदानि सन्ति अत्र केषां परिवर्तनं भवति केषां न परिवर्तनं भवति अनन्तरं कर्तृपदं भवति चेत् अत्र किं करणीयं कर्मपदं भवति चेत् किं करणीयम् अतः एतत् भावे प्रयोगः भवति चेत् किं करणीयम् अनन्तरं कर्मणि प्रयोगतः अत्र कर्तरिप्रयोगः कर्तरिप्रयोगतः कर्मणि प्रयोगः तादृशं करोति चेत् शीघ्रं वयम् अवगच्छामः पदं हि सर्वत्र गुणैः विधीयते गुणैः सर्वत्र पदं गुणैः विधीयते एकैकपदं यदा वयं गच्छामः अग्रे तत्र सर्वं गुणयुक्तः भवतु तदेव विधीयते विधि इत्युक्ते तत्र तादृशमेव करणीयम् इति अस्माकं यदस्ति किल सङ्कल्पः अथवा नियमः तदेव विधीयते एकैकपदमपि गुणयुक्तं भवतु इति विधीयते दुष्कर्म न भवतु दुर्गुणप्रकटनं न भवतु दुराचारः न भवतु इति अर्थे अत्र उक्तमस्ति सर्वत्र यत्र कुत्रापि भवतु दुराचारः मास्तु गीतस्य अर्थं वदतु इति न पृच्छन्ति अस्तु इदानीं शान्तिमन्त्रं वदति वा सर्वे कृपया सर्वे परीक्षार्थम् आगच्छन्तु इदानीं शान्तिमन्त्रं वदामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ
शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम।